आन्तवा गणपतिगं हवामहे कविं कवीना उपमस्रवस्रमम् ज्येष्ठराजं ब्रह्मणस्पद आनशृण्वन्नोतिभिः सीदसादनम् गौरीर्मिमाय सरिलाडिदक्षत्येकपदे द्विपदे जातदशपदे अष्टापदे नवपदे बभूविषे सहस्राक्षरा परमे व्योमन् गौरी सहित श्रीमन्महागणाधिपतये नमः ध्यायामि सुनीते पुनरुस्मानुचक्षुः पुनः प्राणविगणो तेजभोगम् योगपश्येम सूर्यमुच्चरन् दमनुवदे मृडियानस्व अमृतं वै प्राणामृतमापप्राणानेव यथा स्थानमुपक्वयते स्वामिन् सर्वजगन्नाथ यावत् पूजावसानकम् तावत्त्वं प्रीतिभावेन बिम्बेऽस्मिन् सन्निधिं कुरु गणाधिपतये इह आगच्छादीक्षापर्यन्तम् इहं सुखं चिरं तिष्ठन्तु स्वाहा हर नमः पार्वतीपदे हर हर महादेव हर ध्यायामि आवाहनं समर्पयामि तव पादारविन्दयोः पाद्यं समर्पयामि हस्तयोस्वर्घ्यं समर्पयामि मुखे शुद्ध आचमनीयं समर्पयामि औपचारिकस्नानं मकरस्नानं समर्पयामि आपोजिष्ठामयोपवस्तारवूर्जे दधादना हेरणाय दक्षसे योपश्यपदमोनसस्तस्य वाजयते हणः शरीरिव मातरः अरङ्गमामवोजस्य क्षजाजनिन्वदा आपो जनयथा जनः औपचारिकस्नानं समर्पयामि औपचारिकस्नानानन्तरेण पुनः शुद्धोदकम् आन्तवा गणपतिगं हवामहे कविं कवीना उपमस्रवस्रमम् ज्येष्ठराजं ब्रह्मणस्पद आनशृण्वन्नोतिभिः सीदसादनम् गौरीर्मिमाय सरिलाडिदक्षत्येकपदे द्विपदे जातदशपदे अष्टापदे नवपदे बभूविषे सहस्राक्षरा परमे व्योमन् गौरी सहित श्रीमन्महागणाधिपतये नमः ध्यायामि सुनीते पुनरुस्मानुचक्षुः पुनः प्राणविगणो तेजभोगम् योगपश्येम सूर्यमुच्चरन् दमनुवदे मृडियानस्वस्ति अमृतं वै प्राणामृतमापप्राणानेव यथा स्थानमुपक्वयते स्वामिन् सर्वजगन्नाथ यावत् पूजावसानकम् तावत्त्वं प्रीतिभावेन बिम्बेऽस्मिन् सन्निधिं कुरु गणाधिपतये इह आगच्छादीक्षापर्यन्तम् इहं सुखं चिरं तिष्ठन्तु स्वाहा हर नमः पार्वतीपदे हर हर महादेव हर ध्यायामि आवाहनं समर्पयामि तव पादारविन्दयोः पाद्यं समर्पयामि हस्तयोस्वर्घ्यं समर्पयामि मुखे शुद्ध आचमनीयं समर्पयामि औपचारिकस्नानं मकरस्नानं समर्पयामि आपोजिष्ठामयोपवस्तारवूर्जे दधादना हेरणाय दक्षसे योपश्यपदमोनसस्तस्य वाजयते हणः शरीरिव मातरः अरङ्गमामवोजस्य क्षजाजनिन्वदा आपो जनयथा जनः औपचारिकस्नानं समर्पयामि औपचारिकस्नानानन्तरेण पुनः शुद्धोदकम् आन्तवा गणपतिगं हवामहे कविं कवीना उपमस्रवस्रमम् ज्येष्ठराजं ब्रह्मणस्पद आनशृण्वन्नोतिभिः सीदसादनम् गौरीर्मिमाय सरिलाडिदक्षत्येकपदे द्विपदे जातदशपदे अष्टापदे नवपदे बभूविषे सहस्राक्षरा परमे व्योमन् गौरी सहित श्रीमन्महागणाधिपतये नमः ध्यायामि सुनीते पुनरुस्मानुचक्षुः पुनः प्राणविगणो तेजभोगम् योगपश्येम सूर्यमुच्चरन् दमनुवदे मृडियानस्वस्ति अमृतं वै प्राणामृतमापप्राणानेव यथा स्थानमुपक्वयते स्वामिन् सर्वजगन्नाथ यावत् पूजावसानकम् तावत्त्वं प्रीतिभावेन बिम्बेऽस्मिन् सन्निधिं कुरु गणाधिपतये इह आगच्छादीक्षापर्यन्तम् इहं सुखं चिरं तिष्ठन्तु स्वाहा हर नमः पार्वतीपदे हर हर महादेव हर ध्यायामि आवाहनं समर्पयामि तव पादारविन्दयोः पाद्यं समर्पयामि हस्तयोस्वर्घ्यं समर्पयामि मुखे शुद्ध आचमनीयं समर्पयामि औपचारिकस्नानं मकरस्नानं समर्पयामि आपोजिष्ठामयोपवस्तारवूर्जे दधादना हेरणाय दक्षसे योपश्यपदमोनसस्तस्य वाजयते हणः शरीरिव मातरः अरङ्गमामवोजस्य क्षजाजनिन्वदा आपो जनयथा जनः औपचारिकस्नानं समर्पयामि औपचारिकस्नानानन्तरेण पुनः शुद्धोदकम् आन्तवा गणपतिगं हवामहे कविं कवीना उपमस्रवस्रमम् ज्येष्ठराजं ब्रह्मणस्पद आनशृण्वन्नोतिभिः सीदसादनम् गौरीर्मिमाय सरिलाडिदक्षत्येकपदे द्विपदे जातदशपदे अष्टापदे नवपदे बभूविषे सहस्राक्षरा परमे व्योमन् गौरी सहित श्रीमन्महागणाधिपतये नमः ध्यायामि सुनीते पुनरुस्मानुचक्षुः पुनः प्राणविगणो तेजभोगम् योगपश्येम सूर्यमुच्चरन्
క్షరంతమనుదే మృడియానస్వస్తి అమృతం వై ప్రాణామృతమాప ప్రాణానేవ యథా స్థానముపక్వయతే స్వామిన్ సర్వరిగన్నాథ యావత్ పూజావసానకో తావత్తం ప్రీతిభావేన బింబేస్మిన్ సన్నిధిం కురు గణాధిపతయే ఇహ ఆగచ్ఛాదీక్షాది దీక్షా పర్యంతం ఇహం సుఖం చిరం తిష్టంతు స్వాహా హర నమ పార్వతీపదే హర హర మహాదేవ హర ఛాయామి ఆవాహనం సమర్పయామి తమ పాదారవిందయోః పాద్యం సమర్పయామి హస్తయోస్వర్ఘ్యం సమర్పయామి గృహే శుద్ధ ఆచమనీయం సమర్పయామి ఔపచారికస్నానం మకరస్నానం సమర్పయామి ఆపోజిష్టామయోపవస్తారవూర్జే దధాదన హేరణాయ దక్షసే యోపశ్యపదమోనసస్తస్య వాజయతే హణః శతీరివ మాతరః అరంగమామవోజస్సక్షజాయ నిన్వదా ఆపో జనయథా జనః ఔపచారికస్నానం సమర్పయామి ఔపచారికస్నానానంతరేణ పునఃశుద్ధోదకం